शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। सर्वेभ्यो नमो नमः। अयं श्लोकः जगद्गुरु आदिशङ्कराचार्यविरचितस्य प्रपञ्चसारतन्त्रस्य सुप्रसिद्धः मङ्गलश्लोकः अस्ति। अस्मिन् श्लोके शब्दालङ्कारस्य यमकलटानुप्रास अलङ्कारयोः अतीव सुन्दरं चमत्कारिकं च दर्शनं भवति। यत्र शारदा शारदा, वदना वदना, सर्वदा सर्वदा, सन्निधिम् इति समानाः शब्दाः विविधेषु अर्थेषु आवृत्तिं प्राप्नुवन्ति। अस्य श्लोकस्य अन्वयः शारदाम्भोजवदना सर्वदा शारदा अस्माकं वदनाम्बुजे सर्वदा सन्निधिं क्रियात् इति। अस्मिन् श्लोके द्विरुक्तानां शब्दानाम् अर्थान् अवलोकामहे। शारदा भगवती सरस्वती, शारदाम्भोजवदना शरत्कालस्य कमलमिव स्वच्छं सुन्दरं च वदनं यस्याः सा, वदनाम्बुजे वदनम् अम्बुजम् इव तस्मिन् अथवा अस्माकं मुखकमले, सर्वदा ज्ञानं सुखं च इति सर्वं ददाति इति सर्वदा, सर्वदा नित्यं, सन्निधिं समीपे अवस्थानम् अथवा वासं, सन्निधिं श्रेष्ठां ज्ञानरूपिणीं निधिम्। अस्य श्लोकस्य सरलार्थः शरत्कालस्य विकसितकमलसदृशमुखी सर्वसुखप्रदायिनी सा भगवती सरस्वती अस्माकं मुखकमले सर्वदा वासं करोतु, या अस्माकं कृते श्रेष्ठा ज्ञानरूपिणी निधिः अस्ति। अस्य श्लोकस्य मुख्यं तात्पर्यं यत् अस्माकं वाणी सर्वदा पवित्रा, ज्ञानमयी, लोककल्याणकारिणी च भवेत्। एतत् तदा एव सम्भवति यदा शारदादेवी अस्माकं मुखे विराजते। अयं केवलं प्रार्थनाश्लोकः न, अपि तु संस्कृतसाहित्यस्य शब्दालङ्कारस्य अनुपमं निदर्शनमपि अस्ति। अस्य श्रवणेन पठनेन च मनसि अतीव आनन्दः जायते। सर्वे शारदादेव्याः अनुग्रहं प्राप्नुवन्तु इति प्रार्थये। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। विश्वसंस्कृतदिनस्य हार्दिकशुभाशयाः। धन्यवादः। जयतु संस्कृतम्।